अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तथा। ॐ श्रीनागराजाय नमः। फलश्रुतिः एतानि नवनामानि नागानां च महात्मनां सायंकाले पठेन्नित्यं प्रातःकाले विशेषतः। सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत्। सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। इति श्रीनवनागस्तोत्रं सम्पूर्णम्।